नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। मायाकल्पितमातृता मुखमृषाद्वैतप्रपञ्चाश्रयः सत्यज्ञानसुखात्मकश्रुतिशिखोत्थाखण्डधीगोचरः मिथ्याबन्धविधूननेन परमानन्दैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः। ज्ञाननिवर्त्यत्वान्यथानुपपत्तिप्रकरणम् अस्माभिः पठ्यमानम् अस्ति। ह्यः अन्ते एकः प्रश्नः आसीत्। तस्य प्रश्नस्य प्रथमतः समाधानम् उक्त्वा तत्पश्चात् ह्यः यत् पठितं तस्य किञ्चिदिव संक्षेपेण उपपादनं कृत्वा अद्यतनं भागं पश्यामः। ह्यः अन्ते एकः प्रश्नः आसीत्। ब्रह्मभिन्नत्वं यदि निवर्त्यतावच्छेदकम् उच्येत तर्हि तुच्छे अतिप्रसक्तिः स्यात् इति सिद्धौ पंक्तिरस्ति। इत्युक्ते ब्रह्मभिन्नत्वं मिथ्यातुच्छसाधारणम् इति विवक्षा। तुच्छे अतिप्रसक्तिवारणाय असद्भिन्नत्वम् अपि यदि योजितं तर्हि मिथ्यात्वम् एव निवर्त्यतावच्छेदकं भवति इति पंक्तेः अर्थः। तत्र अयं प्रश्नः आसीत्, तुच्छे कोऽपि धर्मः भवितुम् अर्हति वा? ब्रह्मभिन्नत्वं तुच्छे अस्ति, वर्तते इति कृत्वा तत्र अतिप्रसक्तिः स्यादिति उक्तं खलु। किन्तु तुच्छे एकोऽपि धर्मः न भवति, अतः कथं ब्रह्मभिन्नत्वं तुच्छे अतिप्रसक्तम् इति वक्तुं शक्यते इति प्रश्नः आसीत्। तस्य प्रश्नस्य समाधानमुच्यते। मध्वमते तावत् शुक्तिरूप्यस्य अलीकत्वं स्वीकृतम् अस्ति। अस्माभिः यथा व्यवहारार्थं पदार्थत्रयं स्वीक्रियते, सत् मिथ्या असत् चेति अस्माभिः व्यवहारार्थं पदार्थत्रयं स्वीकृतमस्ति। सत्पदार्थः ब्रह्म, मिथ्यापदार्थाः जगति वर्तमानाः सर्वे व्यावहारिकाः प्रातिभासिकाश्च। असत्पदार्थः इत्युक्ते शशशृङ्गादिकम् इति अस्माभिः यथा व्यवहारार्थं पदार्थत्रयं स्वीकृतम् अस्ति, तद्वत् माध्वैः स्वीकृतं वा इत्युक्ते तैः पदार्थद्वयमेव स्वीकृतम् अस्ति। सत्पदार्थः असत्पदार्थश्चेति। तेषां मते शुक्तिरूप्यम् अपि असत्, असदेव शुक्तिरूप्यम् अभात् इति प्रतीत्या शुक्तिरूप्यस्य अपि अलीकत्वं तुच्छत्वं तैः स्वीक्रियते। तर्हि यदि शुक्तिरूप्यस्य तुच्छत्वं वर्तते तर्हि शुक्तिरूप्ये अनेके धर्माः अपि सन्ति। इदं मया न उच्यते। न्यायामृतकारैः प्रथममिथ्यात्वे आक्षेपः कथं कृतः इति पश्यन्तु। अहं तत्रत्याम् एकां पंक्तिं पठामि। शुक्तिरूप्ये अबाध्यत्वरूपसत्त्वव्यतिरेकस्य सत्त्वेन
बाध्यत्वरूप असत्वस्य व्यतिरेका सिद्ध्या साध्यवैकल्याच्च इति कश्चित् दोषः न्यायामृतकारैः प्रथममिथ्यात्वनिरूपणावसरे स्थापितः अस्ति। तत्र अहं किं वक्तुमिच्छामि इत्युक्ते शुक्तिरूप्ये अबाध्यत्वरूपसत्त्वव्यतिरेकस्य सत्त्वेन इत्युक्ते शुक्तिरूप्ये तैः कश्चित् धर्मः अङ्गीकृतः। तर्हि तुच्छे धर्मः नाङ्गीक्रियते इति न। तन्मतरीत्या शुक्तिरूप्यम् अलीकं, शुक्तिरूप्ये तुच्छत्वम् अलीकत्वम् असत्त्वं वर्तते। किं नाम असत्त्वं? बाध्यत्वमिति धर्मः अलीके पदार्थे तैरङ्गीक्रियते। अतः तुच्छे कोऽपि धर्मो नास्ति इति तन्मतम् अनुसृत्य वक्तुं न शक्यते। तथा च यथा तत्र तन्मतरीत्या बाध्यत्वम् अस्ति, तद्वत् ब्रह्मभिन्नत्वम् अपि कुतो न स्यात्? ब्रह्मभिन्नत्वम् अपि तुच्छे भवितुम् अर्हति। तर्हि तुच्छे अतिप्रसक्तिः स्यात्, तद्वारणार्थम् असद्भिन्नत्वम् अपि योजनीयं। तर्हि निवर्त्यतावच्छेदकं मिथ्यात्वम् इत्येव लभ्यते इति तस्य प्रश्नस्य समाधानम्। इतः परं ह्यः अस्माभिः किं पठितं तत् किञ्चित् संक्षेपेण उच्यते। यत्र ज्ञानस्य अधिष्ठानप्रमात्वेन निवर्तकता तत्र निवर्त्यस्य मिथ्यात्वं, तत्रैव निवर्त्यतावच्छेदकं मिथ्यात्वम् इति अस्माकं नियमो वर्तते। अस्मदीयां प्रक्रियां सर्वांशेन उक्त्वा अनन्तरमेव सिद्धिकारैः पूर्वपक्षस्य उपबृंहणं कृतं। तत्र बहूनि स्थलानि तादृशानि प्रदर्शितानि यत्र केषुचित् पदार्थेषु ज्ञाननिवर्त्यत्वं तावदस्ति, किन्तु मिथ्यात्वं तु नास्ति। बहवः पदार्थाः तादृशाः तैः प्रदर्शिताः येषु ज्ञाननिवर्त्यत्वम् अस्ति मिथ्यात्वं विनापि। तर्हि मिथ्यात्वं विनापि यदि ज्ञाननिवर्त्यत्वम् अस्ति, तर्हि ज्ञाननिवर्त्यत्वं प्रपञ्चे अस्ति इत्येतावता प्रपञ्चस्य मिथ्यात्वं कल्पनीयम् इति कुतः उच्यते इति न्यायामृतकारस्य आशयः। तत्र अस्माभिः उत्तरमुक्तम्, अधिष्ठानप्रमात्वेन यत्र ज्ञानस्य निवर्तकता तत्र निवर्त्यस्य मिथ्यात्वं भवति इति शुक्तिरूप्यस्थले अस्माभिः दृष्टम्। तदुपरि न्यायामृतकारैः प्रश्नः क्रियते, भवदुक्तं सम्यक्, किन्तु आत्मज्ञानस्य प्रपञ्चनिवर्तकता अधिष्ठानप्रमात्वेन रूपेण इत्यत्र किं मानम्? श्रुत्या तु आत्मज्ञानं प्रपञ्चनिवर्तकम् इत्येतावदेव उक्तम्। आत्मज्ञाननिष्ठनिवर्तकतावच्छेदकं किम् इति श्रुत्या न उक्तम्। अतः मदुक्तस्थलेषु यथा निवर्तकतावच्छेदकम् अन्यद्वर्तते, तद्वत् सत्यस्यापि प्रपञ्चस्य ब्रह्मज्ञानेन निवृत्तिः कुतो न स्यात् इति तेषाम् आशयः। शुक्तिरूप्यस्थले वेदान्तिना यदुच्यते तन्न्यायामृतकारैरङ्गीकृतम्, किन्तु दुरितादिस्थलेषु तन्नास्ति। कथम् इति बोधनार्थम् एका क्लिष्टा पङ्क्तिः अन्ततो गत्वा अस्माभिः अवलोकिता। तस्याः पङ्क्तेः श्वः अर्थं वदिष्यामि विस्तरेण इति मया प्रतिज्ञातमासीत्। तदनुसारेण अधुना तस्याः पङ्क्तेः अर्थः उच्यते। शुक्तिरूप्यम् अपि ज्ञानेन निवर्तते, शुक्तिज्ञानेन निवर्तते, दुरितं सेतुदर्शनेन निवर्तते, किन्तु शुक्तिरूप्यं मिथ्या, दुरितं तु न मिथ्या। कुतः? किं तयोः वैलक्षण्यम् इति बोधयितुं सा पङ्क्तिः वर्तते। पश्यन्तु, पङ्क्तिः इत्थम्, तन्निवर्त्यस्य तज्ज्ञानसमानविषयक अज्ञान उपादानकत्वरूपमिथ्यात्वं सिद्ध्यति इति युक्तं शुक्त्यादिज्ञानसमानविषयक अज्ञान उपादानकत्वेन रजतादेर्मिथ्यात्वं सेत्वादिदर्शनादिनिवर्त्य दुरितादेस्तु न निवर्तकज्ञानसमानविषयक अज्ञान उपादानकत्वम् इति न मिथ्यात्वं। किं वैलक्षण्यमस्ति इति पश्यन्तु। शुक्तिज्ञानेन रूप्यं निवर्तते। कुतः? शुक्तिज्ञानेन शुक्त्यज्ञानं निवर्तते। शुक्त्यज्ञानं रूप्यस्य उपादानम् इति कृत्वा
उपादाननिवृत्तौ उपादानम् अपि निवर्तते। तद्वत् सेतुदर्शनेन दुरितं निवर्तते इत्यत्र वक्तुं न शक्यते। कुतः? दुरितस्य उपादानकारणं सेतुविषयकम् अज्ञानं न। दुरितस्य उपादानकारणम् अन्यत् किञ्चित् स्यात् खलु। रूप्यस्य उपादानं तु शुक्त्यज्ञानं। शुक्तिरूप्यस्य उपादानम् अज्ञानम्, अज्ञानस्य विषयः शुक्तिः। सम्यक्, अज्ञानस्य विषयः शुक्तिः। वस्तुतः शास्त्रीयया शैल्या वक्तव्यं चेत् अज्ञानस्य विषयः शुक्त्यवच्छिन्न चैतन्यं। किन्तु तत् तिष्ठतु, निरूपणार्थं मया अज्ञानस्य विषयः शुक्तिः इति स्वीक्रियते। सम्यक्, शुक्तिविषयकम् अज्ञानं रूप्यस्य उपादानं। स्पष्टं? यदा शुक्तिज्ञानं जायते, शुक्तिज्ञानम् इत्युक्ते कीदृशं स्यात्? अज्ञानस्य यो विषयः स एव ज्ञानस्यापि विषयः। सम्यक्, शुक्तिज्ञानेन शुक्त्यज्ञानं कुतो निवर्तते? ज्ञानाज्ञानयोः समानविषयकत्वम् अस्ति इति कृत्वा। घटज्ञानेन पटाज्ञानं न निवर्तते, पटज्ञानेन घटाज्ञानं न निवर्तते। शुक्तिज्ञानेन शुक्त्यज्ञानं निवर्तते, तदुपादेयं शुक्तिरूप्यमपि निवर्तते। किन्तु सेतुदर्शनेन दुरितं निवर्तते इत्यत्र सा स्थितिर्नास्ति। सेतुदर्शनम् इत्युक्ते सेतुज्ञानं, सेतुविषयकं ज्ञानं। दुरितं प्रति यदि सेतुविषयकम् अज्ञानम् उपादानं स्यात् तर्हि सेतुज्ञानेन सेतुविषयकम् अज्ञानं निवृत्तम् इति कृत्वा दुरितम् अपि निवर्तेत। तथा नास्ति खलु। अतः दुरितस्य मिथ्यात्वं न आयाति, रूप्यस्य मिथ्यात्वम् आयाति इति पङ्क्तेरर्थः। वैलक्षण्यं सूचयितुं सा पङ्क्तिः। शुक्त्यादिज्ञानसमानविषयक अज्ञान उपादानकत्वेन रजतादेर्मिथ्यात्वं। शुक्तिज्ञानसमानविषयक अज्ञानं रजतस्य उपादानं। सम्यक्, शुक्तिज्ञानस्य यो विषयः स एव अज्ञानस्यापि विषयः, तदेव अज्ञानं रूप्यस्य उपादानम् इति कृत्वा शुक्तिज्ञानेन शुक्त्यज्ञाननिवृत्तौ रजतं निवर्तते, रजतस्य मिथ्यात्वम् इति अस्माभिः उच्यते। दुरितस्थले सा स्थितिर्नास्ति इति अग्रिमपङ्क्त्या। सेत्वादिदर्शनादिनिवर्त्य दुरितादेस्तु न निवर्तकज्ञानसमानविषयक अज्ञान उपादानकत्वम्। निवर्तकज्ञानं सेतुज्ञानं, निवर्तकज्ञानस्य विषयः सेतुः। सम्यक्, सेतुः अज्ञानस्य विषयः न। नाम यत् अज्ञानं दुरितस्य उपादानं स्यात् तदज्ञानम् अन्यत्। सेतुविषयकम् अज्ञानं दुरितस्य उपादानं न। सम्यक्, तर्हि तत्र सेतुदर्शनेन सेतुविषयकम् अज्ञानं निवर्तते, तदेव च अज्ञानं दुरितस्य उपादानम् इति कृत्वा दुरितं निवर्तेत चेत् दुरितं मिथ्या इति सम्यक्। किन्तु तथा नास्ति। स्पष्टं? तर्हि किं जातं? सेत्वादिदर्शनादिनिवर्त्यं यत् दुरितं तस्य उपादानम् अन्यत्, न तु सेतुविषयकम् अज्ञानम्। अतः सेतुदर्शनेन दुरितं निवर्तते चेदपि शास्त्रप्रामाण्यान् निवर्तते, मिथ्यात्वान् न निवर्तते। स्पष्टम्? एवञ्च तर्हि पूर्वपक्षस्य उपसंहारः कथं कर्तव्यः? बहूनि स्थलानि प्रदर्शितानि। सेतुदर्शनस्य विहितक्रियात्वेन रूपेण दुरितनिवर्तकत्वं, तद्वत् आत्मज्ञानस्यापि विहितत्वात् निवर्तकत्वं भवतु। अधिष्ठानप्रमात्वेन रूपेण आत्मज्ञानस्य निवर्तकत्वं मास्तु। अधिष्ठानप्रमात्वेन यदि आत्मज्ञानस्य निवर्तकत्वं, तदानीं खलु निवर्त्यस्य प्रपञ्चस्य मिथ्यात्वम् आगच्छति। विहितत्वात्, शास्त्रविहितत्वात्, शास्त्रेण उक्तम् आत्मज्ञानं प्रपञ्चस्य निवर्तकं, तर्हि सत्योऽपि प्रपञ्चः निवर्तताम्। विहितक्रियात्वमेव आत्मज्ञाननिष्ठनिवर्तकतावच्छेदकं भवतु। विहितक्रियात्वेन रूपेण आत्मज्ञानं प्रपञ्चस्य निवर्तकं चेत् यथा दुरितस्य मिथ्यात्वं न आगच्छति, तद्वत् प्रपञ्चस्यापि मिथ्यात्वं न आगच्छति। सम्यक्, इदं एवं रूपेण पूर्वपक्षस्य निगमनं वर्तते। एवञ्च आत्मज्ञानस्य
अंगीकृता वा इति वा? न पूर्वपक्षी शुक्तिरूप्यस्थले वेदान्तिनां प्रक्रियाम् अंगीकरोति। न श्रूयते वा? पूर्वपक्षी शुक्तिरूप्यस्थले वेदान्तिनां प्रक्रियाम् अंगीकरोति, प्रपञ्चस्थले न अंगीकरोति। तर्हि इयम् अपेक्षा नास्ति यत् अधिष्ठानज्ञानत्वं नाम अज्ञाननाशकज्ञानत्वम् इति पूर्वपक्षिणा स्वीकर्तव्यं। किन्तु भवता उच्यते खलु अधिष्ठानज्ञानत्वं नाम अज्ञाननाशकज्ञानत्वं वा अज्ञानसमानविषयकप्रमात्वं वा इति यत्किञ्चित् भवतु, शुक्तिरूप्यस्थले तादृशी प्रक्रिया युज्यते, प्रपञ्चे न युज्यते इति एतावानेव पूर्वपक्षिणाम् आशयः वर्तते। तन्मते तथा अस्ति वा इति इदानीं प्रश्नो नास्ति। शुक्तिरूप्ये भवता यदुक्तं तन्मया अङ्गीक्रियते। तत्र अधिष्ठानज्ञानत्वं नाम अज्ञाननाशकज्ञानत्वम् इति वा भवता उच्यताम्, अज्ञानसमानविषयकप्रमात्वम् इति वा उच्यताम्, तत्तिष्ठतु। शुक्तिरूप्यस्थले सम्यक्, प्रपञ्चस्य स्थले तन्न सम्यक् इत्येव पूर्वपक्षिणाम् आशयः। यदा जल्पकथा प्रचलति तदानीं दोषं वक्तुं नाम प्रतिवादिनां प्रक्रियाम् अङ्गीकृत्यापि दोषाभिधानं कर्तुं शक्यते एव। तत् स्वकीयमते न सिद्धं चेदपि क्लेशो नास्ति। प्रतिवादिना अङ्गीक्रियते खलु, तावता तां प्रक्रियाम् आश्रित्य दोषाभिधानं कर्तुं शक्यते। अतः मध्वमते अधिष्ठानज्ञानत्वं नाम अज्ञाननाशकज्ञानत्वम् इति अस्ति वा इत्युक्ते अहं तन्न जानामि, किन्तु अस्माकं मते तु अस्ति, सिद्धान्तिनां मते तु अस्ति। तर्हि सिद्धान्त्यभिमतां प्रक्रियामाश्रित्य दूषणं वक्तुं शक्यते एव। एवं तथा च किं जातम्? एवञ्च सम्यक् श्रूयते खलु? एवञ्च आत्मज्ञानस्यापि विहितक्रियात्वेन निवर्तकत्वसम्भवात् अधिष्ठानज्ञानत्वेन च निवर्तकत्वे मानाभावात् न आत्माज्ञान उपादानकत्वरूपमिथ्यात्वसिद्धिः प्रपञ्चस्य। आत्म अज्ञानम्, आत्मविषयकम् अज्ञानं प्रपञ्चस्य उपादानं यदि स्यात् तर्हि प्रपञ्चः मिथ्या स्यात्, तथा न। प्रपञ्चस्य अज्ञानोपादानकत्वं मास्तु। आत्मज्ञानस्य प्रपञ्चनिवर्तकत्वं कुतः इत्युक्ते विहितक्रियात्वेन रूपेण भवतु इति पूर्वपक्षिणाम् आशयः अस्ति। सम्यक्। इतः परं सिद्धान्तो वक्तव्यः। सिद्धान्तिनाम् आशयः अत्यन्तं सरलः वर्तते। पूर्वपक्षिणा यानि यानि स्थलानि प्रदर्शितानि तत्र सर्वत्र निवर्तकतावच्छेदकं, कुत्रचित् विहितक्रियात्वं, कुत्रचित् विषयदोषदर्शनत्वं, कुत्रचित् गरुडध्यानत्वं, कुत्रचित् प्रतियोगित्वम् इति बहूनि स्थलानि प्रदर्शितानि। तेषु एकं स्थलम् आत्मज्ञाननिष्ठनिवर्तकता नाम तेषु अन्यतमः धर्मः आत्मज्ञाननिष्ठनिवर्तकतावच्छेदको भवतु। अधिष्ठानप्रमात्वेनैव रूपेण निवर्तकत्वम् इत्यत्र मानं नास्ति इति पूर्वपक्षिणा उक्तं खलु। सिद्धान्तिना किमुच्यते? सर्वाणि उदाहरणानि पुनरुक्त्वा तत्र तु प्रतियोगित्वं वा विहितक्रियात्वं वा ज्ञाननिष्ठनिवर्तकतावच्छेदकं भवितुमर्हति। आत्मज्ञाननिष्ठनिवर्तकतावच्छेदकं तु प्रतियोगित्वं वा उत्तरगुणत्वं वा विषयदोषदर्शनत्वं वा विहितक्रियात्वं वा न भवितुमर्हति। अतः पारिशेष्यात् अधिष्ठानप्रमात्वमेव स्वीकर्तव्यं भवति इति सिद्धान्तिनाम् आशयः अस्ति। आत्मज्ञाननिष्ठनिवर्तकतावच्छेदकम्, आत्मज्ञानं प्रपञ्चस्य निवर्तकम्। आत्मज्ञाने निवर्तकता वर्तते। निवर्तकतावच्छेदकं किम् इति प्रश्नः। सिद्धान्तिनां मतं निवर्तकतावच्छेदकम् अधिष्ठानप्रमात्वम्। इदं स्वीक्रियते चेदेव निवर्त्यस्य मिथ्यात्वं लभ्यते इति सिद्धान्तिनाम् आशयः। पूर्वपक्षिणा किमुक्तमस्ति? बहुत्र
यत्र यत्र ज्ञाननिवर्त्यत्वं सम्भाव्यते तानि सर्वाणि स्थलानि सङ्गृहीतानि तत्र ज्ञानस्य निवर्तकत्वं केन केन रूपेण इत्युक्ते कुत्रचित् विहितक्रियात्वेन रूपेण कुत्रचित् ध्यानत्वेन रूपेण कुत्रचित् प्रतियोगित्वेन रूपेण कुत्रचित् विषयदोषदर्शनत्वेन रूपेण इति बहूनि स्थलानि प्रदर्शितानि आत्मनः आत्मज्ञानस्यापि निवर्तकत्वमस्ति तर्हि एतेषु प्रदर्शितेषु यत्किञ्चिदेकम् आत्मज्ञाननिष्ठनिवर्तकतावच्छेदकं भवतु अधिष्ठानप्रमात्वमेव कुतः तत्र श्रुतिः मानं न इति पूर्वपक्षिणा उच्यते सिद्धान्तिना किं वक्तव्यं भवदुक्तानि सर्वाणि स्थलानि मया परिशीलितानि तत्र यथा प्रतियोगित्वं निवर्तकतावच्छेदकं तद्वद् आत्मज्ञाननिष्ठनिवर्तकतावच्छेदकं तन्न वक्तुं शक्यते यथा विहितक्रियात्वं निवर्तकतावच्छेदकं कुत्रचित् तद्वद् आत्मज्ञाननिष्ठनिवर्तकतावच्छेदकं विहितक्रियात्वं न वक्तुं शक्यते इति सोपपत्ति सयुक्ति प्रतिपादनं सिद्धान्तिना क्रियते तर्हि अन्यः कोऽपि धर्मः निवर्तकतावच्छेदकत्वेन न लभ्यते इति कृत्वा परिशेषात् अवशिष्टमेकमेव अधिष्ठानप्रमात्वं तर्हि तेनैव रूपेण आत्मज्ञानस्य प्रपञ्चनिवर्तकत्वं तर्हि अधिष्ठानप्रमात्वेन रूपेण यदि निवर्तकत्वं तर्हि निवर्त्यस्य प्रपञ्चस्य अज्ञानकल्पितत्वरूपं मिथ्यात्वं सिद्ध्यति इति सिद्धान्तसारः इतः परम् उपपादनीयं प्रतियोगित्वं निवर्तक आत्मज्ञाननिष्ठनिवर्तकतावच्छेदकं न भवति इति सर्वं क्रमेण तेन यत् यत् स्थलमुक्तं तत् सर्वम् आलोच्य तद्वत् अत्र वक्तुं शक्यते वा न वक्तुं शक्यते इति निरूपणीयम् अस्ति सिद्धान्तिना अत्रोच्यते तर्हि अधिकानि स्थलानि सन्ति चेत् तानि उच्यन्ताम् यदि पश्यन्तु यत्र यत्र ज्ञाननिवर्त्यत्वं सम्भाव्यते अथवा प्रसिद्धमस्ति तत्सर्वं न्यायामृतकारैः गृहीतमेव तत्र निवर्तकतावच्छेदकधर्मः यो यः वर्तते सः सर्वोऽपि निर्दिष्टः एव सः प्रकारः न सम्भवति चेत् अन्यः प्रकारः अस्ति चेत् सः उपस्थापनीयः तत्र निवर्तकतावच्छेदकं किमस्ति इति पश्यामः तन्निवर्तकतावच्छेदकं प्रकृते आत्मज्ञाननिष्ठनिवर्तकतावच्छेदकं सः धर्मः भवितुम् अर्हति न वा इति आलोचयामः इदानीं न्यायामृतकारैः यानि स्थलानि प्रदर्शितानि न्यायामृतकारैः निवर्तकतावच्छेदकधर्माः ये ये प्रदर्शिताः ते सर्वेपि प्रकृतस्थले न सम्भवन्ति इति उच्यते चेत् प्रकृते न्यायामृतकारैः उद्भावितस्य दोषस्य समाधानं तु भवति इतः परम् अन्योपि दोषः केनचित् आक्षिप्यते चेत् तस्य समाधानार्थं यत्नं कुर्मः एवम् अत्रोच्यते आत्मज्ञानस्यापि अधिष्ठानज्ञानत्वेनैव प्रपञ्चं प्रति निवर्तकत्वात् इति प्रतिज्ञा सम्यक् कुतः प्रकारान्तर असम्भवात् भवदुक्तः कोऽपि प्रकारः अत्र न सम्भवति तर्हि मदुक्तप्रकारः स्वीकर्तव्यः अन्यथा प्रकारान्तरं प्रदर्शनीयं पुनश्चिन्तनार्थम् अवकाशः अस्ति सम्यक् प्रकारान्तर असम्भवात् इत्युक्ते पारिशेष्यादिति परिशेषन्यायेन तथा हि इत्यारभ्य न्यायामृतकारैः यद्यत् स्थलं प्रदर्शितं तत्सर्वम् आलोचनीयं पश्यन्तु प्रथमं स्थलं किं प्रदर्शितं ज्ञानस्य हि स्वप्रागभावं पूर्वतन नाम ह्यः पठितमस्माभिः ज्ञानस्य हि स्वप्रागभावं प्रति प्रतियोगित्वेन निवर्तकता इति उक्तं किल तद्वत् आत्मज्ञानस्य प्रपञ्चनिवर्तकता प्रतियोगित्वेन रूपेण भवितुम् अर्हति वा इति चिन्तनीयं सम्यक् वा ज्ञानं स्वप्रागभावस्य निवर्तकं ज्ञाने निवर्तकता वर्तते निवर्तकतावच्छेदकं प्रतियोगित्वं तद्वत् आत्मज्ञानं प्रपञ्चस्य निवर्तकम् आत्मज्ञाने निवर्तकता वर्तते सम्यक् निवर्तकतावच्छेदकं किम् प्रतियोगित्वमिति कथं प्रपञ्चस्य अभावरूपत्वं वर्तते वा प्रागभावस्य निवृत्तिं करोति ज्ञानं केन रूपेण यतः प्रागभावस्य प्रतियोगी ज्ञानम् अतः ज्ञानं प्रागभावस्य निवृत्तिं करोति
सम्यक् प्रपञ्चस्य प्रतियोगी वा आत्मज्ञानं? प्रपञ्चः भावरूपः खलु। तर्हि आत्मज्ञाने प्रतियोगित्वं न आगच्छति। तर्हि प्रतियोगित्वेन रूपेण आत्मज्ञानं प्रपञ्चस्य निवर्तकम् इति कथम्? सम्यक् अवगतम्? अवगतं खलु? इतोपि एकः महान् दोषः अत्र वर्तते। वस्तुतस्तु इदम् उदाहरणमेव दुष्टं। ज्ञानं प्रागभावस्य निवर्तकमेव न। ज्ञानं स्वप्रागभावस्य निवर्तकं न। कुतः? निवर्तकमित्युक्ते निवृत्तिजनकं खलु। निवर्तकमित्युक्ते निवृत्तिजनकं खलु। निवृत्तिजनकमित्युक्ते निवृत्तेः प्राक् अपेक्षितं खलु। पूर्वक्षणवृत्तित्वम् अपेक्षितं। यदा ज्ञानप्रागभावो वर्तते तदानीं ज्ञानं नास्त्येव। तर्हि ज्ञानं कथं प्रागभावस्य निवर्तकम्? अवगम्यते वा? वस्तुतः तार्किकाणामपि इदमेव मतं। ज्ञानप्रागभावनिवर्तकं ज्ञानमिति न, ज्ञानप्रागभावनिवृत्तिरेव ज्ञानम्। प्रागभावस्य निवृत्तिः प्रतियोगिरूपा इति अस्ति सिद्धान्तः। अवगम्यते वा? कस्यापि प्रागभावस्य निवर्तकः प्रतियोगी कथं न भवति? निवर्तकः इत्युक्ते निवृत्तिजनकः, निवृत्तिं प्रति कारणं। कारणमित्युक्ते पूर्वक्षणवृत्तित्वम् अपेक्षितं। तर्हि प्रागभावस्य निवृत्त्यर्थं प्रतियोगी पूर्वमेव वर्तते इति वक्तुं शक्यते वा? प्रतियोगी एव पश्चात् जायते खलु। अतः तार्किकाणां किं मतमस्ति? ज्ञानप्रागभावनिवृत्तिः ज्ञानम्। इदम् अनुपलब्धिपरिच्छेदे पुनरपि पठितुं शक्यते। प्रागभावध्वंसः प्रतियोगिरूपः इति वर्तते। अतः ज्ञानं प्रागभावस्य निवर्तकं, ज्ञाननिष्ठनिवर्तकतावच्छेदकं प्रतियोगित्वम् इति न। तदुदाहरणमेव सम्यक् नास्ति। सम्यक् अवगतं? पश्यन्तु। एवं कुत्र? सम्यक् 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 आचार्याः पश्यन्तु। उभयथा समाधानमस्ति। प्रथमं तु ज्ञानं प्रागभावस्य निवर्तकं केन रूपेण? प्रतियोगित्वेन रूपेण इति अङ्गीक्रियते चेदपि आत्मज्ञानं प्रपञ्चस्य निवर्तकं केन रूपेण इत्युक्ते प्रतियोगित्वेन रूपेण इति वक्तुमेव न शक्यते, प्रपञ्चस्य भावरूपत्वात् इति प्रथमं समाधानं। द्वितीयं समाधानं किं? भवदुक्तः दृष्टान्तः एव सम्यक् नास्ति इति अग्रे पङ्क्तौ एव अस्ति। इति कुत्र लिखितमस्ति? प्रागभावस्य भावरूपत्वम् इति। नाम भावरूप अभावस्य सर्वस्यापि भावत्वम् अस्ति इति वा? एतावत्पर्यन्तं मया प्रागभाव अनङ्गीकारपक्षः इति श्रुतः आसीत्, किन्तु एकोऽप्यभावः नाङ्गीक्रियते इति तु मया न श्रुतमस्ति। अहं तद्विषये चिन्तनं करोमि। बृहदारण्यके कुत्र अस्ति इदं? न कस्मिन् सन्दर्भे? बृहदारण्यकं महती उपनिषत् खलु। नाम आदौ प्रथमे अध्याये अस्ति वा? इदं पश्यामि। मया इदं न गृहीतमासीत् एतावत्पर्यन्तं यत् भगवत्पादैः तथा उक्तमिति। एकोऽप्यभावः नाङ्गीक्रियते इति तैरुक्तमिति मया न दृष्टमस्ति। तद्दृष्ट्वा वक्तव्यम्। इदानीं तु पङ्क्त्यर्थं
पश्यामः पङ्क्तौ किमुक्तं तथा हि प्रतियोगित्वं तावत् न अवच्छेदकम् कुतः प्रपञ्चस्य भावरूपत्वात् सम्यक् प्रपञ्चस्य भावरूपत्वं खलु वर्तते आत्मज्ञानं प्रपञ्चस्य निवर्तकं केन रूपेण इत्युक्ते प्रतियोगित्वेन रूपेण इति कदा वक्तुं शक्यते प्रपञ्चः यदि अभावरूपः स्यात् तर्हि वक्तुं शक्येत किन्तु प्रपञ्चस्य भावरूपत्वं खलु वर्तते सम्यक् अतः आत्मज्ञानस्य निवर्तकत्वं प्रतियोगित्वेन रूपेण इति वक्तुं न शक्यते इति समाधानम् उक्त्वा वस्तुतः सः दृष्टान्तः एव सम्यक् न इति अग्रिमपङ्क्तौ उच्यते ज्ञानस्य प्रागभावनिवृत्तिरूपत्वेन प्रतियोगित्वेन प्रागभावनिवर्तकत्व असिद्धेश्च ज्ञानस्य प्रागभावनिवर्तकत्वम् असिद्धम् ज्ञानस्य प्रागभावनिवर्तकत्वम् असिद्धम् कुतः ज्ञानं प्रागभावनिवृत्तिः न तु प्रागभावनिवर्तकम् सम्यक् ज्ञानं प्रागभावनिवृत्तिः ज्ञानं प्रागभावनिवृत्तिरूपं ज्ञाने प्रागभावनिवृत्तिरूपत्वं वर्तते किं न वर्तते प्रागभावनिवर्तकत्वं न वर्तते तर्हि प्रागभावनिवर्तकत्वमेव न वर्तते चेत् ज्ञाननिष्ठनिवर्तकतावच्छेदकं प्रतियोगित्वम् इति कथनस्य का अपेक्षा सम्यक् अवगम्यते ज्ञानस्य प्रागभावनिवृत्तिरूपत्वेन अवगतं ज्ञानं प्रागभावनिवृत्तिः ज्ञाने प्रागभावनिवृत्तिरूपत्वं वर्तते ज्ञानस्य प्रागभावनिवृत्तिरूपत्वेन प्रतियोगित्वेन प्रागभावनिवर्तकत्व असिद्धेश्च ज्ञानं प्रागभावस्य निवर्तकमिति अयमंशः एव असिद्धः तर्हि प्रतियोगित्वेन रूपेण ज्ञानस्य प्रागभावनिवर्तकत्वम् इति तु दूरे निरस्तम् सम्यक् इदं जातं द्वितीयं स्थलं किमुक्तमासीत् उत्तरज्ञानेन पूर्वज्ञानं नश्यति सम्यक् उत्तरज्ञानेन पूर्वज्ञाननिवृत्तिर्भवति उत्तरज्ञानं निवर्तकं निवर्तकतावच्छेदकं विरोधिगुणत्वं सम्यक् तद्वत् प्रकृते भवति वा इति पश्यतु आत्मज्ञानेन प्रपञ्चो निवर्तते सम्यक् आत्मज्ञानेन प्रपञ्चो निवर्तते सम्यक् खलु तर्हि इदानीम् आत्मज्ञाननिष्ठनिवर्तकतावच्छेदकं किम् उत्तरगुणत्वम् इति वक्तुं शक्यते वा इति चिन्तयन्तु भोः नियमः कः अस्ति योग्यविभुविशेषगुणानां स्वोत्तरवर्तिगुणनाश्यत्वम् इदानीं प्रपञ्चनिवर्तकत्वम् इत्युक्ते आकाशादीनां निवृत्तिं करोति इति खलु आकाशादिकं गुणो वा आकाशादिकम् आत्मविशेषगुणो वा विभुविशेषगुणः चेत् आत्मज्ञानेन सह निवर्तते आत्मज्ञानस्य निवर्तकता उत्तरविरोधिगुणत्वेन इति वक्तुं शक्यते किन्तु आकाशादिकम् आत्मविशेषगुणः एव न सम्यक् किञ्च इदमेकं समाधानं द्वितीयं समाधानं किमित्युक्ते आत्मज्ञानस्य उत्तरविरोधिगुणत्वेन निवर्तकता इति उच्यते चेत् इच्छायाः अपि आकाशादिनिवर्तकत्वं स्यात् इच्छा मम इच्छा उत्पन्ना इत्युक्ते इच्छा अपि आत्मविशेषगुणः खलु आत्मविशेषगुणः नाम अनन्तरं पश्चाज्जायमानः यः योग्यविभुविशेषगुणः सः पूर्वतनं नाशयति तर्हि इच्छया अपि प्रपञ्चनिवृत्तिः स्यात् ज्ञानं नापेक्षितम् इच्छा मम काचित् इच्छा उत्पन्ना आत्मसाक्षात्कारो न उत्पन्नः इच्छा उत्पन्ना चेत् विरोधिगुणत्वम् अपेक्षितम् उत्तरविरोधिगुणत्वं तदिच्छायामस्ति तर्हि कयाचित् इच्छया अपि प्रपञ्चस्य निवृत्तिः स्यात् यदि भवदुक्तप्रकारेण निवर्तकतावच्छेदकं विरोधिगुणत्वम् इति स्वीक्रियते चेत् इच्छया अपि प्रपञ्चस्य निवृत्तिः स्यात् अङ्गीक्रियते वा न क्रियते सम्यक् तर्हि अस्मिन् उदाहरणे दोषद्वयं नाम उदाहरणे दोषो नास्ति एतदुदाहरणानुसारेण निवर्तकतावच्छेदकं प्रकृत दार्ष्टान्तिके उत्तरविरोधिगुणत्वं भवतु इति न सम्यक् तत्र किं कारणमिति उच्यते पश्यतु नापि उत्तरगुणत्वम् आकाशादेः आत्मविशेषगुणत्वाभावात् भोः उत्तरगुणेन पूर्वतनः गुणः निवर्तते आकाशादिकम् आत्मगुणो वा न नापि उत्तरगुणत्वम् आकाशादेः आत्मविशेषगुणत्व अभावात् स्पष्टम् अपरः दोषः इच्छादेरपि प्रपञ्चनिवर्तकत्वापाताच्च
यदि भवदुक्तप्रकारेण आत्मज्ञाननिष्ठनिवर्तकतावच्छेदकम् उत्तरगुणत्वं तर्हि उत्तरगुणः इत्युक्ते इच्छापि उत्तरगुणः भवति। तर्हि इच्छा उत्पन्ना चेदपि आकाशादेः निवृत्तिः स्यात्। सम्यक् अयम् अपि दोषः अस्मिन् पक्षे वर्तते। इच्छादेरपि प्रपञ्चनिवर्तकत्व आपाताच्च। सम्यक् तृतीयं स्थलं किम् उक्तमासीत्? बुद्ध्यादयः अष्ट आत्ममात्रविशेषगुणाः इति तर्कसङ्ग्रहे वर्तन्ते। बुद्धिः ज्ञानम् इच्छा कृतिः इति एकं लिस्ट् वर्तते आत्मनः विशेषगुणाः इति। ते आत्मविशेषगुणाः इति उच्यन्ते। किन्तु अत्र केवलम् आत्मविशेषगुणः इति न, योग्याः अपि भवेयुः। यतोहि आत्मविशेषगुणेषु धर्मः अपि अन्तर्भवति, सः उत्तरगुणेन न निवर्तते। योग्यविभुविशेषगुणानां योग्याः ये विभुद्रव्याणां विशेषगुणाः, तत्र गुणाः द्विविधाः, विशेषगुणाः सामान्यगुणाः इत्यपि एका पट्टिका तार्किकैः कृता वर्तते। तत्र योग्याः ये विभुद्रव्यस्य विशेषगुणाः तेषामेव स्वोत्तरवर्तिगुणनाश्यत्वम् इति नियमः अस्ति। तदनुसारेण अत्र बुद्ध्यादयः अष्टौ आत्ममात्रविशेषगुणाः इति प्रायः मूले पङ्क्तिरेव अस्ति, तर्कसङ्ग्रहे मूले एव अस्ति। ते गुणाः अत्र विवक्षिताः सन्ति। तत्र इच्छापि अन्तर्भवति। एवम् इदानीं तृतीयं स्थलं किमासीत्? संस्कारं प्रति फलत्वेन इति। सम्यक् संस्कारं संस्कारः स्मृतिं जनयति। संस्कारस्य फलं स्मृतिः। स्मृतिः किं करोति? स्वजनकं संस्कारं नाशयति। तर्हि स्मृतिः निवर्तिका, स्मृतिः संस्कारनिवर्तिका, स्मरणं संस्कारनिवर्तकं, स्मरणे निवर्तकता वर्तते। निवर्तकतावच्छेदकं किं? फलत्वं। सम्यक् फलं स्वकारणस्य नाशं करोति इत्याशयः। तद्वत् आत्मज्ञानं प्रपञ्चस्य नाशं करोति इति वक्तव्यं। स्मरणं स्वजनकसंस्कारस्य नाशं यथा करोति, किमर्थं करोति? फलत्वात्। निवर्तकतावच्छेदकं फलत्वं। संस्कारस्य फलं स्मरणं। सम्यक् खलु? संस्कारस्य फलं स्मरणं, फलत्वेन रूपेण संस्कारे निवर्तकता वर्तते। स्मृतौ निवर्तकता वर्तते। स्मृतिः संस्कारस्य निवर्तिका खलु? तर्हि स्मृतौ निवर्तकता वर्तते। निवर्तकतावच्छेदकं फलत्वं। सम्यक् तद्वत् प्रकृते वक्तुं शक्यते वा? आत्मज्ञानेन प्रपञ्चो निवर्तते। प्रपञ्चस्य फलं वा आत्मज्ञानम्? आकाशादीनां फलम् आत्मज्ञानं चेत् फलत्वेन रूपेण निवर्तकता इति स्यात्। संस्कारस्य फलं स्मृतिः, फलत्वेन रूपेण स्मृतेः संस्कारनाशकत्वं। किन्तु प्रपञ्चस्य फलम् आत्मज्ञानं न। तर्हि फलत्वेन रूपेण आत्मज्ञानस्य निवर्तकता इति कथं वक्तव्यं? न शक्यते। तदेव अत्र उक्तं। नापि फलत्वेन संस्कारस्य स्मरणजनकत्ववत् आकाशादेः आत्मज्ञानजनकत्व अभावात्। विलक्षणो दृष्टान्तः इति। भवता उक्तं स्थलं सम्यक्, किन्तु तद्वदत्र न भवति। अत्र वैलक्षण्यमस्ति। संस्कारस्य फलं स्मृतिः स्वजनकं संस्कारं नाशयति। तद्वदत्र वक्तव्यं चेत् किं वक्तव्यम्? आकाशादीनां फलम् आत्मज्ञानम् आकाशादेः नाशकम्। एवमस्ति वा? आकाशादेः फलं न आत्मज्ञानं। तर्हि फलत्वेन रूपेण आत्मज्ञानस्य आकाशादिनिवर्तकत्वम् इति वक्तुं न शक्यते। अयमेको दोषः। द्वितीयो दोषः तृतीयमिथ्यात्वे एव अस्माभिः दृष्टः। भोः तदपि उदाहरणं सम्यक् नास्ति। स्मृतेः संस्कारनाशकत्वं नाङ्गीक्रियते इति उच्यते। संस्कारस्य स्मृत्यनाश्यत्वेन उदाहरण असिद्धेश्च। सम्यक् इदं तृतीयमिथ्यात्वे निरूपितम् अस्ति। तत्रत्यां पङ्क्तिं पठामि, संस्कारस्य उद्बोधो भवति वा इति पश्यन्तु। नापि ज्ञाननिवर्त्ये संस्कारे अतिव्याप्तिः स्मृतित्वेन स्मृतेः संस्कारनिवर्तकत्वे मानाभावात् स्मृतौ हि जातायां संस्कारो दृढो भवति इति अनुभवसिद्धम्। तेषां दृढतरत्वञ्च समानविषयकसंस्कारानेकत्वम् इत्यादि पङ्क्तयः सन्ति। सम्यक् तत्र इदं स्पष्टं
किं स्पष्टं स्मृत्या संस्कारस्य नाशः न क्रियते त्रिफलत्वेन रूपेण स्मृतेः संस्कारनाशकत्वं वर्तते तद्वदात्मज्ञानस्य फलत्वेन रूपेण प्रपञ्चनाशकत्वं भवतु इति कथं दृष्टान्तः एव सम्यक् नास्ति तदेव कुत्र गतं नापि फलत्वेन संस्कारस्य स्मरणजनकत्ववत् आकाशादेः आत्मज्ञानजनकत्व अभावात् संस्कारस्य स्मृत्यनाश्यत्वेन उदाहरण असिद्धेश्च सम्यक् स्पष्टम् अग्रे विषयदोषदर्शनस्य किमासीत् रागादिकं प्रति विषयदोषदर्शनत्वेन निवर्तकता इति उक्तं खलु इदमपि उदाहरणं सम्यक् नास्ति कथम् इति प्रक्रिया निरूप्यते तत्र आदौ पङ्क्तौ किञ्चित् शोधनम् अस्ति अहं पङ्क्तिं पठामि तद्वदेव अस्ति चेत् सम्यक् अन्यथा किञ्चित् कुण्डलं कर्तव्यमस्ति ब्राकेट् मध्ये पाठः स्थापनीयः अस्ति आदौ पङ्क्तिं पठामि अनन्तरं तस्य अर्थं पश्यामः विषयदोषदर्शनस्य तु रागादिनिवर्तकत्वं बलवदनिष्ट अननुबन्धी इष्टसाधनत्वभ्रमरूपतत्कारणनिवर्तकत्वेन इति न प्रकृत उदाहरणात् अतिरिच्यते किञ्चित् एकं पदम् अधिकमस्ति खलु ओ तत् पूर्वमेव ब्राकेट् मध्ये अस्ति वा तर्हि क्लेशो नास्ति किं रागादिकारणीभूत ब्राकेट् एव खलु वस्तुतः तस्य अपेक्षा नास्ति यतोहि अग्रेपि कारणीभूत इति सः अंशः तत्र अग्रिमपदे एव आगच्छति पश्यन्तु तत्र का प्रक्रिया इति ज्ञातव्यं रागादिकं प्रति किं कारणम् इति जानन्ति वा कस्मिंश्चित् वस्तुनि रागो भवति तत्र किं कारणम् उभयं द्वयं ज्ञातव्यम् इदं वस्तु बलवदनिष्टं न जनयति इति ज्ञातव्यम् इष्टसाधनम् इत्यपि ज्ञातव्यं सम्यक् वा यदि कश्चित् पदार्थः बलवन्तम् अनिष्टं जनयति तर्हि तादृशपदार्थे रागो नास्ति सम्यक् अथवा येन पदार्थेन अस्माकम् इष्टमेव किमपि न सिद्ध्यति तस्मिन्नपि पदार्थे रागो नास्ति तर्हि द्वयं ज्ञातव्यमस्ति बलवदनिष्ट अननुबन्धित्वं ज्ञातव्यम् इष्टसाधनत्वं ज्ञातव्यं सम्यक् एतद्वयं ज्ञायते चेत् तत्र वस्तुनि रागो भवति सम्यक् तर्हि विषये अस्माकं रागः कुतः विषयेषु विषये इत्युक्ते इन्द्रियविषयेषु भोग्यपदार्थेषु अस्माकं रागः कुतः इत्युक्ते बलवदनिष्ट अननुबन्धित्वं ज्ञातम् इष्टसाधनत्वं च तत्र गृहीतम् अतः तत्र रागो भवति सम्यक् सम्यक् वा सम्यक् हाँ एवं सम्यक् सम्यक् मया प्रश्नः अवगतः सुरापानादौ प्रवृत्तिर्भवति सुरापानादौ रागः अस्ति कुतः रागः अनिष्टं जनयति इति ज्ञात्वापि रागः सम्यक् खलु अयमेव प्रश्नः तर्हि कथम् इति अहं गृहे पायसं करोमि पायसे किञ्चित् सुगन्धो भवतु इत्येतदर्थं किमपि फुड् कलर् अथवा एसेन्स् स्थापयामि भवान् मम गृहं प्रति आगच्छति अहं भवते पायसं ददामि वदामि अत्र मया किञ्चित् आर्टिफिशियल् फ्लेवर् स्थापितम् अस्ति अनिष्टं भवितुमर्हति आर्टिफिशियल् किमपि स्थापितं चेत् इसेन्स् केमिकल् एव खलु सम्यक् तथापि भवान् निस्सङ्कोचं भक्षयति जानाति अनिष्टं भवितुमर्हति अनिष्टम् अस्य किञ्चिदनिष्टजनकत्वं तु अस्त्येव इति जानन्नपि पायसं भक्षयति सम्यक् इष्टसाधनत्वं तु अवगतमेव बुभुक्षा वर्तते बुभुक्षा निवृत्तिर्भवति अतः इष्टसाधनत्वं तु अस्त्येव पायसं भक्षयति न वा भक्षयति यद्यहं वदामि मया अत्र किञ्चित् विषमपि स्थापितमस्ति
तर्हि पायसं भक्षयति वा? बलवदनिष्टं जनयेत् खलु, किञ्चिदनिष्टं सोढुं शक्यते, बलवदनिष्टं जनयेत्। इदानीं सुरापानं क्रियते चेत् झटिति मरणमेव भवति इति जानाति चेत् सः न पिबति। यस्य लिवर् दोषो वर्तते तस्य महती इच्छा स्यात्, किन्तु सः जानाति खलु किञ्चिदपि पीयते चेत् मरणमेव इति जानन् यदि करोति तर्हि सः मनुष्येषु न गणनीयः, सः पशुः इति वक्तव्यं। सम्यक् वा? बलवदनिष्टं जनयति इति ज्ञानमस्ति चेत् तत्र प्रवृत्तिर्न भवति। किञ्चिदनिष्टं तु पठनादौ अपि अस्ति। पठनं क्रियते न वा? किञ्चिदनिष्टं भवति। इष्टसाधनम् इत्यपि ज्ञायते। पठनं क्रियते चेत् अग्रे कालान्तरे सम्यक् जाब् प्राप्तुं शक्यते इत्यादिकं ज्ञायते। इष्टसाधनत्वं, पठने इष्टसाधनत्वम् अस्ति, अनिष्टजनकत्वम् अपि अस्ति, किन्तु बलवन्तम् अनिष्टं जनयति वा? सोढुं शक्यते तावदेव अनिष्टं जनयति खलु, तर्हि पठ्यते। येन चिन्तितं बलवदनिष्टं पठनेन भविष्यति, सः न पठिष्यति। सम्यक् वा? तद्वदेव सुरापानेपि। सुरापाने मनुष्याणां प्रवृत्तिर्भवति। तत्र किं कारणम् इत्युक्ते अनिष्टसाधनत्वं तेन न अवगतमस्ति इति। किञ्चित् अनिष्टं तु सह्यते इत्येव। सम्यक्। प्रकृते किमस्ति? मया रागं प्रति किं कारणमिति उक्तं। रागं प्रति किं कारणं? बलवदनिष्ट अननुबन्धित्व विशिष्ट इष्टसाधनत्वं गृहीतं चेत् रागो भवति। तर्हि रागः वारणीयः चेत् किं कर्तव्यं? तत् कारणं वारणीयं। सम्यक्। तर्हि विषयदोषदर्शनं किं करोति? रागस्य यत् कारणं तन्नाशयति। विषये दोषदर्शनं भवति इत्यस्य कोऽर्थः? विषयस्य बलवदनिष्टजनकत्वम् अवगम्यते इत्यर्थः। विषये दोषं पश्यति, अस्य कोऽर्थः? बलवदनिष्टमिदं जनयिष्यति इति जानाति, तर्हि कारणं गतम् इति कृत्वा रागोऽपि निवर्तते। विषयदोषदर्शनत्वेन तत्र निवर्तकता नास्ति, किन्तु शुक्तिरूप्ये यथा निवर्त्यता तद्वत् शुक्तिरूप्यं कथं निवर्तते? शुक्तिज्ञानेन कारणं निवृत्तं, शुक्तिज्ञानेन शुक्त्यज्ञानं निवृत्तम् इति कृत्वा शुक्तिरूप्यं निवर्तते खलु। तद्वत् विषयदोषदर्शनं किं करोति? रागस्य यत् कारणं तन्निवर्तयति। तर्हि कारणनिवृत्तौ रागोऽपि निवर्तते। विषयदोषदर्शनेन रागो निवर्तते यथा शुक्तिज्ञानेन रूप्यं निवर्तते। सम्यक् अवगतं वा? अवगम्यते? तदेव अत्र उक्तम्। विषयदोषदर्शनस्य तु रागादिनिवर्तकत्वं बलवदनिष्ट अननुबन्धि इष्टसाधनत्व भ्रमरूप तत्कारणनिवर्तकत्वेन। सम्यक्। प्रत्येकं पदस्य अर्थः अवगतो वा? बलवदनिष्ट अननुबन्धि इष्टसाधनत्व भ्रमः आसीत्, अतः रागः आसीत्। सम्यक्। विषये रागः कुतः आसीत्? एतादृशः भ्रमः आसीत् इति कृत्वा। तर्हि भ्रमः कारणं रागस्य, तर्हि भ्रमरूपकारणनिवर्तकत्वं कुत्र वर्तते? विषयदोषदर्शने वर्तते। तर्हि तेन रूपेण इव निवर्तकता, विषयदोषदर्शनत्वेन रूपेण निवर्तकता नास्ति। अतः किमुच्यते सिद्धिकारैः? न प्रकृत उदाहरणात् अतिरिच्यते। प्रकृतमुदाहरणं शुक्तिरूप्यं, तद्वदेव जातं। कारणं निवर्त्यते इति कृत्वा कार्यमपि नास्ति। सम्यक्। साक्षात् कार्यनिवर्तकत्वं नास्ति, कारणनिवृत्तिद्वारा कार्यनिवर्तकत्वम् अस्ति। सम्यक्। शुक्तिरूप्यतुल्यत्वात्। स्पष्टम्? इदानीं गरुडध्यानं वा अग्रिमम्? अननुबन्धि अजनकः, अप्रयोजकः। अनुबन्धि प्रयोजकः, अननुबन्धि अप्रयोजकः। बलवदनिष्टस्य प्रयोजको न भवति, बलवदनिष्ट अननुबन्धि। इदानीं गरुडध्यानं विषं निवर्तयति। सम्यक्। इदम् उदाहरणमेव पुनः समीचीनं नास्ति, यतु गरुडध्यानं ज्ञानमेव न। अवगम्यते वा? ज्ञानेन निवृत्तिर्भवति, ज्ञाने निवर्तकता वर्तते। निवर्तकतावच्छेदकं किम् इति खलु प्रश्नः चलति। तेन एकम् उदाहरणमेव उक्तं। गरुडध्यानेन विषं निवर्तते, सत्यमपि विषं निवर्तते, विषस्य मिथ्यात्वं तु नास्ति इति उक्तं खलु। तद्वत् प्रकृतेपि भवतु इत्युक्ते कथं भवतु? गरुडध्यानं ज्ञानमेव न इति अस्माकं सिद्धान्तः विस्तरेण आकरे निरूपितमस्ति।
समन्वयाधिकरणे वा जन्माद्यधिकरणे वा इदं निरूपितं। ननु ज्ञानं नाम मानसी क्रिया इत्यादि पङ्क्तयः सन्ति। एकवारम् आकरं पश्यन्तु। आकरः ज्ञायते खलु? आकरः इत्युक्ते प्रस्थानत्रयभाष्यं तट्टीकाः वाचस्पत्यं वा विवरणं वा एते सर्वेपि आकरग्रन्थाः। आकरे बहुधा प्रयत्नेन इदं निरूपितं। ध्यानम् अन्यत्, ज्ञानम् अन्यत्। ज्ञानं तु वस्तुतन्त्रं, ध्यानं तु पुरुषतन्त्रं। कर्तुम् अकर्तुम् अन्यथा वा कर्तुं शक्यते। इच्छाजन्यं भवति ध्यानं, ज्ञानं तु इच्छाजन्यं न, वस्तुतन्त्रं तत्। प्रमाणमस्ति चेत् भवत्येव। मम इच्छा नास्ति द्रष्टुं, किन्तु चक्षुरुद्घाटितं चेत् दृश्यते एव। इच्छायाः तत्र सामग्र्यां प्रवेशो नास्ति, ध्यानसामग्र्याम् इच्छा प्रविष्टा। तर्हि ध्यानम् अन्यत्, ज्ञानम् अन्यत्। सम्यक्। अतः इदम् उदाहरणमेव न। गरुडध्यानं तु न प्रत्युदाहरणं। कुतः? ध्यानस्य रागादेरिव ज्ञानत्व अनभ्युपगमात्। रागः इत्युक्तेपि अन्तःकरणवृत्तिः, ज्ञानम् इत्युक्तेपि अन्तःकरणवृत्तिः, ध्यानम् इत्युक्तेपि अन्तःकरणवृत्तिः। किन्तु एतासाम् अन्तःकरणवृत्तीनां परस्परं वैलक्षण्यमस्ति खलु? कामः, सङ्कल्पः, विचिकित्सा, श्रद्धा, अश्रद्धा इति एका श्रुतिरस्ति। एताः सर्वाः अपि मनसो वृत्तयः एव, किन्तु परस्परं वैलक्षण्यमस्ति न वा? तर्हि ध्यानमिति अन्या वृत्तिः, ज्ञानम् इति अन्या वृत्तिः। सम्यक्। तर्हि अत्र तदुदाहरणत्वेन कथमुक्तं? गरुडध्यानं तु न उदाहर्तव्यं। कुतः? ध्यानस्य रागादेरिव ज्ञानत्व अनभ्युपगमात्। सम्यक्। अग्रिमे वाक्ये शोधनम् अस्ति। भवतां पुस्तके कथम् इति पश्यन्तु। ज्ञानस्य इच्छा अनधीनत्वेन तदधीन ध्यानापेक्षया वैलक्षण्यात्। उभयत्र ज्ञान इति लिखितं वा? अग्रिमं ध्यानमपेक्षितं। ज्ञानम् इच्छा अनधीनं, ध्यानं तु इच्छा अधीनं। सम्यक्। तर्हि ध्यानमेव मुख्यः पाठः। सः कुण्डलितः अस्ति वा? ध्यानं तत्र कट् एव कुर्वन्तु, तस्य अपेक्षैव नास्ति। द्वयोर्वैलक्षण्यं बोधयितुं खलु सा पङ्क्तिः। पश्यन्तु। ज्ञानस्य किञ्चित् हिन्दी भाषा प्रभावः अपेक्षितः स्पष्टप्रतिपत्त्यर्थं चेत् ज्ञानस्य, इदानीं स्पष्टं भेदः अवगम्यते। ज्ञानम् अन्यत्, ध्यानम् अन्यत्। सम्यक्। ज्ञानस्य इच्छा अनधीनत्वेन तदधीन ध्यानापेक्षया वैलक्षण्यात्। स्पष्टं वा? स्पष्टं च एतदाकरे समन्वयाधिकरणे इदम् अत्यन्तं विस्तरेण प्रतिपादितं वर्तते। अस्तु। इदानीं तुष्यतु दुर्जनन्यायेन अग्रिमं समाधानं। तुष्यतु दुर्जनन्यायः ज्ञायते वा? अभ्युपगम्य। अस्तु नाम ध्यानम् अपि ज्ञानमिति भवतु, तथापि विहितक्रियात्वेन खलु तत्र निवर्तकत्वम् इति। ज्ञानत्वेपि तस्य सेतुदर्शनपक्षान्नातिरेकः। पृथक् किमर्थम् उदाहरणमुक्तं? सेतुदर्शनस्थले निवर्तकतावच्छेदकं यथा विहितक्रियात्वं तद्वद् गरुडध्यानेपि शास्त्रप्रामाण्यमस्ति। शास्त्रेण विहितमिति कृत्वा विषनिवर्तकत्वम् आगच्छति। अन्यथा कथं? गरुडध्यानेन विषं निवर्तते, किं प्रमाणं? शास्त्रमेव प्रमाणं। तर्हि विहितक्रियात्वेन रूपेण एव निवर्तकत्वम् इति स्वीकर्तव्यं चेत् तत्तु सेतुदर्शनस्थले यथा अस्ति तथैव। पृथक् उदाहरणं किमर्थं? सम्यक् अवगम्यते? तदेव। ज्ञानत्वेपि तस्य सेतुदर्शनपक्षान्नातिरेकः शास्त्रविहितत्व अविशेषात्। यथा सेतुदर्शनं शास्त्रविहितं तद्वद् गरुडध्यानम् अपि शास्त्रविहितम्। उभयत्र शास्त्रविहितम् अविशिष्टं वर्तते। स्पष्टम्? केवलं सेत्वादिदर्शनवत् विहितक्रियात्वमेव अवशिष्यते। इदानीं सर्वे पक्षाः दूषिताः। इदानीम् एकः पक्षः अवशिष्यते। सेतुदर्शनस्य विहितक्रियात्वेन रूपेण दुरितनिवर्तकत्वं तद्वदात्मनः अपि विहितक्रियात्वेन, शास्त्रेण विहितं खलु, अतः विहितक्रियात्वेन रूपेण प्रपञ्चनिवर्तकत्वं भवतु इति एकः एव पक्षः अवशिष्टः। अन्येषाम् उदाहरणानां तत्र समाधानम् उक्तं। केवलं सेत्वादिदर्शनवत् विहितक्रियात्वम् अवशिष्यते इत्युक्ते आत्मज्ञाननिष्ठनिवर्तकतावच्छेदकत्वेन एकम् अवशिष्टं।
फलत्वं वा प्रतियोगित्वं वा विषयदोषदर्शनत्वं वा गरुडध्यानत्वं वा इदं सर्वं गतम् एकम् अवशिष्टमस्ति तदपि न सम्भवति इति अग्रे तच्च न सम्भवति कुतः वो ज्ञाने विहितक्रियात्वं भवितुमर्हति वा पूर्वोक्तरीत्या ज्ञानं वस्तुतन्त्रं पुरुषतन्त्रं न यत् पुरुषतन्त्रं तत् कर्तुम् अकर्तुम् अन्यथा वा कर्तुं शक्यते ज्ञानं न तथा इति जन्माद्यधिकरणे अपि समन्वयाधिकरणे अपि विस्तरेण निरूपितं खलु तदेव अत्र निरूप्यते तच्च न सम्भवति कुतः ज्ञानस्य कर्तुम् अकर्तुम् अशक्यत्वेन विधेयत्व अयोगात् ज्ञाने विधेयत्वमेव नास्ति ज्ञानं विधातुमेव न शक्यते क्रिया विधातुं शक्यते ज्ञानं वस्तुतन्त्रं न पुरुष इच्छाधीनं तच्च न सम्भवति ज्ञानस्य कर्तुम् अकर्तुम् अशक्यत्वेन विधेयत्व अयोगात् विस्तरेण च ज्ञाने विधिः आकरेषु निराकृतः आकरेषु ज्ञाने विधिः विस्तरेण निराकृतः वर्तते सम्यक् निराकरिष्यते च इहापि अत्रापि तृतीयपरिच्छेदे ज्ञाने विधिर्न सम्भवति इति निरूपणं भविष्यति सम्यक् वा तर्हि सेतुदर्शने कथं सेतुदर्शनमपि ज्ञानं खलु तत् कथं विधीयते इति एकः प्रश्नः सेतुदर्शनं तु विधीयते आत्मज्ञानं न विधीयते कुतः उभयत्र ज्ञानत्वमस्त्येव सेतुदर्शनम् अपि ज्ञानम् आत्मज्ञानमपि ज्ञानम् उभयत्र ज्ञानत्वं वर्तते किन्तु भवान् वदति सेतुदर्शनस्य विहितक्रियात्वेन रूपेण निवर्तकता आत्मज्ञानस्य तु न सम्भवति आत्मज्ञाने विधेयत्वं नास्ति तर्हि सेतुदर्शने कथम् इति एकः प्रश्नः अस्ति इमं प्रश्नम् अग्रिमकक्षायां पश्यामः सम्यक् वा पश्यन्तु अद्य अस्माभिः अन्ततो गत्वा किं पठितम् एकवारं पङ्क्तिं पठित्वा किं जातं केवलं सेत्वादिदर्शनवत् विहितक्रियात्वम् अवशिष्यते तच्च न सम्भवति ज्ञानस्य कर्तुम् अकर्तुम् अशक्यत्वेन विधेयत्व अयोगात् विस्तरेण च ज्ञाने विधिः आकरेषु निराकृतः निराकरिष्यते च इहापि सेतुदर्शने कथम् इति चेत् सा प्रक्रिया उच्यते किं वैलक्षण्यमस्ति सेतुदर्शनं तु विधीयते आत्मज्ञानं न विधीयते किं वैलक्षण्यं द्वयोः इति अग्रिमपाठे पश्यामः कोऽपि प्रश्नः अस्ति वा पङ्क्तिसमन्वयो भवति खलु बालबोधिनीं पठन्तु ग्रन्थालये पुस्तकं स्यात् वङ्गदेशीयमेव पुस्तकं तत् अवश्यं बालानां यथा बोधः स्यात् तथैव लिखितम् अस्ति अवश्यं तं ग्रन्थम् उपजीव्य अध्ययनं कुर्वन्तु एवं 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 अग्रे एवं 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 तद् अग्रिम मया प्रश्नः अवगतः अग्रिमकक्षायाम् उत्तरमुच्यते Actually, I didn't understand your question. Yeah, I will ask the organizers to mail you the details. अस्तु समापयामः मायाकल्पितमातृता मुखमृषाद्वैतप्रपञ्चाश्रयः सत्यज्ञानसुखात्मकश्रुतिशिखोत्थाखण्डधीगोचरः मिथ्याबन्धविधूननेन परमानन्दैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः।
स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।